ॐ श्री गुरुभ्यो नमः। ॐ श्री परमात्मने नमः। శ్రీకృష్ణ కర్ణామృతం 101వ శ్లోకం నుండి 110వ శ్లోకం వరకు. గళద్వ్రీడాలోలా మదనవనిత గోపవనిత మధుస్ఫీతం గీతం కిమపి మధురా చాపలధురా సమజృంభగుంభా మధురిమగిరాం మాదృశగిరాం त्वयि स्थाने जाते दधति च फलं जन्म च फलम् भुवनं भवनं विलासिनी श्रीस्तनयस्तामरसासन स्मरश्च परिचार परम्परा सुरेन्द्र स्तपति त्वच्चरितं विभो विचित्रम् देवस्त्रिलोकी सौभाग्यकस्तूरीतिलकाङ्कुरः जीयाद्व्रजाङ्गनानङ्ग केलीललितविभ्रमः प्रेमदञ्च मे कामदञ्च मे वेदनञ्च मे वैभवञ्च मे जीवनञ्च मे जीवितं च मे दैवतञ्च मे देवनापरम् माधुर्येण विजृम्भतां वाचोनस्तनवैभवे चापल्येन विवर्धन्तां चिन्तानस्तव शैशवे यानि त्वच्चरितामृतानि रसानलेह्यानि धन्यात्मनां ये वाचापलशैशवव्यतिकरा राधापराधोन्मुखाः या वा भावितवेणुगीतगतयो लीलामुखाम्भोरुहे धारावाहिकया वहन्तु हृदये तान्येव मे भक्तिस्त्वयि स्थिरतरा भगवन् यदि स्यात् दैवेन नः फलितदिव्यकिशोरवेशे मुक्ति स्वयं मुकुलिताञ्जलि सेवते स्मान् धर्मार्थकामगतयः समयप्रतीक्षाः जय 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 देव देव देवा त्रिभुवनमङ्गलदिव्यनामधेया जय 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 बालकृष्ण देवा श्रवणमनोनयनामृतावतारा तुभ्यं निर्भरहर्षवर्षविवशावेश स्फुटाविर्भवत् भूयश्चापलभूषितेषु सुकृतां भावेषु निर्भासते श्रीमद्गोकुलमण्डनाय महते वाचां विदूरस्फुरन् माधुर्यैकरसार्णवाय महसे कस्मैचिदस्मै नमः। ईशानदेवचरणाभरणेन नीविदामोदरस्थिरयशः स्तबकोद्गमेन लीलाशुकेन रचितं तव देव कृष्ण कर्णामृतं वहतु कल्प शतान्तरेऽपि। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. శ్రీకృష్ణ కర్ణామృతము
ప్రథమాశ్వాసము సమాప్తము.